प्रभातं नमः संस्कृताय स्वागतम् अस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं सम्प्रति वार्ताः श्रूयन्ताम्। वक्फ परिष्करणस्य विधेयकमण्डनं नवदेहली वक्फ बोर्ड नामक संस्थायाः अधिकारस्य न्यूनीकरणार्थं वक्फ विधेयकं 24+2 इति केन्द्र सर्वकारः लोकसभायां मण्डनम् अकरोत्। केंद्र संसदीय व्यवहार अल्पसंख्याक विभाग सचिव किरण रिजिजुः विधेयकस्य मण्डनम् अकरोत्। एतद् विधेयकम् इदानीं राजकीय संघर्षाय कारणम् अभवत्। सद्य वक्फ बोर्ड नामक संस्था द्वारा प्राप्तान् एकपक्षीयाधिकारान् न्यूनीकर्तुं केन्द्र सर्वकारः निर्धारितवान्। पूर्वतने नियमे वक्फ समितये अधिकाधिकारो प्रदत्तो अवर्तत। श्रोतारः नूतनवार्तां मुख्यवार्तां च वयम् अग्रे पुनः पठामः शृणुमश्च। राष्ट्रपतये फिजी गौरवम् नवदेहली भारतस्य राष्ट्रपतये द्रौपदी मुर्मुवर्यायै फिजी देशस्य अत्युन्नता नागरिक गौरव प्रशस्ते कंपानियन ऑफ द ऑर्डर ऑफ फिजी प्रदत्ता। फिजी देशाध्यक्षः तो विलियम मेव लिले राष्ट्रपतये प्रशस्तिं प्रादात्। फिजी देशं प्रति राष्ट्रपतेः दिनद्वय प्रवासं गतवती। एषा प्रशस्तिः उभयोः देशयोः स्नेहसम्बन्धस्य प्रतिबिम्बमिति राष्ट्रपतिः अवदत्। भारतस्य राष्ट्रपतेः एतद्द्वीपराष्ट्रं प्रति आद्य प्रवासः। फिजी देशस्य अत्युन्नतं गौरवं प्राप्तवतीं राष्ट्रपतिं द्रौपदी मुर्मु वर्यां गृहसचिव अमित शाह अभ्यनन्दत्। श्रोतारः मुख्यवार्तां पुनः पठामः। रेलवे विधेयकं 24+2 इति प्रस्तापिता। नवदेहली लोकसभायां रेल मंत्री श्री अश्विनी वैष्णवः 9 दिनाङ्के शुक्रवारे रेलवे विधेयकं 24+2 इति प्रस्तापितवान्। विधेयकस्य उद्देश्यं 89-90 वर्षस्य रेलवे अधिनियमस्य संशोधनं कृत्वा रेलवे मण्डलस्य अधिकारान् वर्धयितुं परिचालनदक्षतानाम् उन्नतीकरणम् विधेयकस्य प्रमुखयोजनाः सन्ति। भारतीय रेलवे मण्डल नियमस्य 95-90 वर्षे पुनः 89-90 वर्षे रेलवे विधेयकम् एकीकरणं कृतम्। एतेन पूर्वयोजनां निषिध्य रेलवे नियन्त्रकनियमरूपरेखां सरलीकर्तुं प्रयत्नैः रेलवे अधिनियमे अन्तर्गतः परिवर्तनस्य उद्देश्यं रेलवे मण्डलस्य संविधानं रचनां च सुव्यवस्थितं कर्तुं वर्तते, येन रैल मार्ग सञ्चालनस्य समग्र रक्षणं वर्धते इति अवदत्। आपत्काल घोषणा मास्को रशिया देशे उक्रेन देशस्य सेनादलैः विरलं सीमाबाहिकम् आक्रमणम् अनुवर्तितम् अस्ति। अतः रशिया देशः कुर्स्क प्रदेशे आपत्कालस्य घोषणाम् अकरोत्। आक्रमणस्य आरम्भात् कनिष्ठपक्षतः 5 नागरिकाः निहताः सन्ति। षड्भिः बालैः सह 31 जनाः व्रणिताः अभवन्। रशिया देशस्य प्रादेशिकाधिकारी अलेक्सी स्मिर्नोवः अस्य प्रदेशस्य प्रवेशकर्तॄणां प्रतिस्पर्धिदलानां निरोधाय आपत्काल घोषणा अनिवार्या इति अवदत्। अगस्त मासस्य 6 दिनाङ्के 20 युद्धवाहनैः सह सहस्रम् उक्रेन देशीय सेनादलानि षड्जापत्तनस्य सविधे रशियादेशं प्राविशन् इति मास्को नगरस्य पत्रिकाः वार्तां प्राकटयन्। आदिनं तदा बहुषु ग्रामेषु संग्रामाः प्राचलन्।
तुर्क प्रदेश अनेकत्र वायुदलेन जागरा प्रदत्ता सीम प्रदेशेभ्यः सहस्रशः जनाः स्थलान्तरम् अनियन्त सर्वे सार्वजनिकाः कार्यक्रमाः स्थगिताः सन्ति। अग्रे सरामः। संपर्के सन्ति नवदेले विषमा परिस्थित्या उद्विग्ने बांग्लादेशे वास्तव्या भारतीया नागरिकाः बांग्लादेशस्य राजतान्त्रिक कार्यालयानां सम्पर्के सन्ति इति भारतस्य विदेशांग व्यवहार सचिवालयस्य वक्ता रणधीर जयस्वालः माध्यमं प्रत्यवदत्। सः स्ववाचम् अनुवर्तयन् बांग्लादेशे सम्प्रति बांग्लादेशे 9,000 विद्यार्थिभिः सह आहत्य 49,000 भारतीयाः निवसन्ति। तेषां सुरक्षतां दृढयितुं सर्वकारः राजतान्त्रिक कार्यालयस्य निरन्तरं सम्पर्के वर्तते। राजतान्त्रिक कार्यालयानां पुनः कार्यारम्भाय देशस्य परिस्थितिः शान्ता भवेत् तद्भवति इति विश्वसीमा इति अवदत्। तदनु प्रश्नम् उत्तरन् सः बांग्लादेशस्य निकटपूर्व प्रधानमन्त्रिणे शेख हसीना वर्याय भारत देश निवासाय अल्पावधिकानुमतिः एव दत्ता। बांग्लादेशस्य अल्पसंख्यातानां स्थितिं सर्वकारः सूक्ष्मतया परिशीलयन् अस्ति। अल्पसंख्यातानां योगक्षेम वहनाय संघ संस्थाभिः कृतानां प्रयत्नानां विवृतिपत्राणि प्राप्तानि इति व्यवृणो। प्रिय मित्राणि, नूतन वार्तां पुनः पठामि। ताजमहल रक्तदुर्गश्च वक्फत्वं जबलपुर मध्य प्रदेशस्य बुरहानपुर मंडलस्य कानिचन प्रसिद्धानि स्मारकाणि स्वस्य इति राज्य वक्फ मंडले 11 वर्षेभ्यः पूर्वम् आदेशं प्राकटयत्। इदानीन्तम आदेशः मध्य प्रदेशस्य उच्च न्यायालयः न्यसेधयत्, अपि च तानि स्थलानि रिक्तीकर्तुं च आदिशत्। प्रकरणस्य विचारणायां वक्फ मंडल्याः न्यायवादिनाम् उपरि कोपं दर्शितवान् न्यायपीठं ताजमहल रक्तदुर्गं चापि वक्फ स्वत्वम् इति घोषयन्ति। यदा कदापि यूयं स्वत्वम् अस्माकम् इति घोषयन्ति श्वः भारतदेशे वक्फ स्वत्वम् इति घोषयिष्यन्ति तदा किं कार्यम्? यूयं घोषयित्वा स्वत्वम् अस्मदीयम् इति वदन्ति, तथा कर्तुं न अवकाशं न दद्मः इति न्यायपीठं जागरां प्रादात्। बुरहानपुर दुर्गे विद्यमानं स्वत्वं केन्द्र सर्वकारस्य चतुरोत्तर 90 इति वर्षस्य पुरातन स्मारक संरक्षण नियमानुसारम् एतत् सर्वं पुरातत्व सर्वेक्षण विभागः संरक्षणं कुर्वन् अस्ति इति वदामः इति वादम् अकरोत्। एतत् पुरस्कृतवान् उच्च न्यायालयस्य एक सदस्य पीठं वक्फ मंडल्य आदेशं न्यष्कासयत्। प्रिय मित्राणि, पुनः नूतन वार्तां पठामि। अंबानी वेतनं न स्वीकरोत्। नवदेहले 1.5 लाख कोटि स्वत्वेन देशस्य धनिकोद्यमीषु अपरः मुकेश अंबानी निरन्तरं 4th वर्षेऽपि स्वस्य रिलायंस उद्यमेन वेतनं न स्वीकरोत्। 8,200 तथा 9,200 तमे वर्षे आर्थिक वर्षे 15 कोटि रूप्यकाणि प्राप्तवान् एषः। 9,200 वर्षस्य कोविड संक्रमणे वेतन स्वीकारम् अत्यजत्। उद्यम संस्था इयं पूर्ववत् आय प्राप्ति पर्यन्तं वेतनं न प्राप्नोमि इति निर्धारितवान् आसीत्। प्रयोग रहित औषधं भवत्। नवदेहली अमेरिका ब्रिटेन जापान ऑस्ट्रेलिया कनाडा यूरोपीय प्रयोग रहित औषधं भवतु। नवदेहली अमेरिका ब्रिटेन जापान ऑस्ट्रेलिया कनाडा यूरोपीयन देशेषु अनुमोदितानि औषधानि भारते प्रयोग परीक्षां विना उपयोक्तुं केन्द्र सर्वकारः अनुमोदत्। केन्द्र सर्वकारः अन्वमोदत। भारतीय औषध नियंत्रण पुस्तिका एतं विषयं प्राकटयत्। अत्यपरूपाभ्यः व्याधिभ्यः उपयुज्यमानानि औषधानि जीन सेल्युलार
चिकित्सा उत्पन्नानि संक्रमण संदर्भे उपयुज्यमानानि नूतनौषधानि विशेषरक्षणाय उपयुज्यमानौषधानि लक्ष्यार्ह चिकित्सक प्रगतियुतानि नूतनौषधानि प्रयोग परीक्षातः मुक्तिं प्राप्नुवन्। अग्रे सरामः प्रिय मित्राणि। पंचलक्ष प्रेषणं साध्यं मुंबई यूपीए द्वारा इतः पूर्वं 1 लक्ष पर्यन्तं प्रेषणाम् अवकाश आसीत्। इदानीं तन्मितिः 5 लक्ष रूप्यकाणां पर्यन्तं वर्धिता। भारतीय संचय वित्तकोषस्य रिजर्व बैंक ऑफ इंडिया आर्थिक नीति समितेः सभानन्तरं राज्यपाल शक्तिकांत दास यूपीए द्वारा 5 लक्ष रूप्यकाणि प्रेषयितुम् अर्हन्ति इति सूचयत्। निरीक्षानुगुणं रेपो मूल्ये परिवर्तनं न अभवत्। रेपो मूल्यं 7.5% मध्ये एव वर्तते। मात्रार्थं सस्यारोपणं कोलंबो मात्रार्थं सस्यमिति अभियानस्य अंगतया श्रीलंका भारतदेशयोः स्नेहतोरणम् आगस्ट मासस्य 8मे दिनाङ्के उदघाटि। श्रीलंका देशस्य संसदः सभापतेः महिन्द यापाबेयवर्धन श्रीलंका देशस्य भारतीय राजतान्त्रिकाधिकारी संतोष जावर्यस्य श्री जयवर्धनपुरस्थे श्रीगन्धस्य राष्ट्रोद्याने श्रीलंका भारतदेशयोः स्नेहतोरणम् उदजीघाटताम्। श्रीलंका देशस्य सचिवः प्रसन्न रणतुंगः श्रीलंका भारतदेशयोः संसदीय स्नेह संघस्य पदाधिकारिणः ज्येष्ठाः अधिकारिणश्च सस्यारोपण द्वारा कार्यक्रमे भागम् अहवन्। अशो कार्यक्रमः हरित भविष्यस्य बद्धतां संकेतयति। अग्रे पुनः वार्तां शृणुमः। परिस्थिति विचाराः अचर्चत्। नवदेहले भारतस्य विदेशांग व्यवहाराणां सचिवः जयशंकरः आगस्ट मासस्य 8मे दिनाङ्के ब्रिटेन देशस्य विदेशांग कार्यदर्शिना डेविड डल्यामिना सह अचर्चत्। तदा बांग्लादेशस्य पश्चिम एशिया भागस्य च परिस्थिति विचाराः चर्चापथम् आनीयन्त। सामाजिक माध्यमे सन्देशं ददत् जयशंकरः ब्रिटेन देशस्य विदेशांग कार्यदर्शी दूरवाणीं स्व्यकरोत्। बांग्लादेश पश्चिम एशिया भागानां विषयः चर्चितः इति प्राकटयत्। पाकिस्तानेन आम्रफलोपायनम्। नवदेहली पाकिस्तानस्य राजदूत कार्यालयः कांग्रेस नायकं राहुल गांधी संयोज्य विपक्षस्य 7 नायकेभ्यः आम्रफलपेटिका उपायनरूपेण प्रेषयत्। राजतांत्रिक भागरूपेण राहुल गांधी, कपिल सिब्बल, शशि तरूर, मोहम्मदुल्लाह नक्खे, जियाउल रहमान बर्क, अफजल अंसारी, इकरा हसन इत्येतेभ्यः आम्रफलानि सम्प्रेषितानि। बांग्लादेशे सेना विधेयो भारत विरोधी च सर्वकार विद्वान् डॉक्टर वीडी हेगड़े मैसूरु इयन्ति वर्षाणि भारतपरा शेख हसीना वर्या बांग्लादेशस्य प्रधानमंत्री स्थाने सन्निवेशिता आसीत्। भारते यस्य कस्य वा पक्षस्य सर्वकारोऽस्तु नाम शेख हसीना वर्यायाः भारतपरता न्यूना न जाता इति कथ्यते। इदानीं सा प्रधानमंत्री पदाच्चाविता सेनामुख्येन तस्याः पदत्यागो बलात्कारितः। अस्मिन् विषये द्वे कारणे अन्विष्येते। आरक्षण विरोधोऽत्र प्रथमं कारणं, किन्तु भारत विरोधिनः सर्वकारस्य स्थापना द्वितीयं कारणं। तदेव आसीत् बलीयः कारणं पदत्यागं देशत्यागं च युगपत् कृतवती। शेख हसीना वर्या बांग्लादेशम् अग्रे करिचिन् प्रति निवर्तते इति तस्याः पुत्रेण यद् व्याहृतं तत्तु चिन्तनम् अर्हति। 15 वर्षाणि प्रधानमन्त्रिपदे अविरतं स्थित्वा कार्यं कृतवती याम् अवमाननां प्राप्नोत् सा तां न अर्हति इति केचित् अभिप्रायन्ति। यूके देशो हसीना वर्यायै शरणं ददाति न वा इति प्रश्नस्य उत्तरम् अद्यावधि न लब्धम्।
सम्प्रति हसीनावर्या भारते तिष्ठति इति निर्णीतम् एतेन भारत विरोधिना क्रोधिताः इति वक्तुं शक्यते। हसीनावर्यायाः पदत्यागस्य अनन्तरं पलायनान्तरश्च पलायना पलायन अनन्तरञ्च बांग्लादेशे तद्विरोधिभिः न केवलं हिंसाचरणं कृतम् अराजकपरिसरोऽपि निर्मितः। तै न केवलं हसीनावर्यायाः अवामि लीग् पक्षस्य कार्यालयाः नाशिताः, कार्यकर्तारश्च ताडिताः। न एतावद् एव बांग्लादेशम् अधिवसन्तो अल्पसङ्ख्याताः हिन्दवः पीडिताः, तेषां देवालयाश्च नाशिताः। बांग्लादेशस्य कुटिला राजनीतिः हिन्दू विरोधम् एव स्वपुंसपत्यम् इव स्वीचिकीर्षति इति प्रतिभाति। हिन्दू विरोधो वा भारत विरोधो वा बांग्लादेशम नहीं नहीं रक्षति। प्रिय श्रोतारा, सर्वाः संस्कृत वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मंगलम भवतु। जयतु संस्कृतम, जयतु वार्ता। साथियों, आप पहली बार इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकॉन बटन को ऑन करेंगे और प्रतिदिन आप सुबह संस्कृत में समाचार सुनेंगे।